ऊ महाकाली महा महाकन्या सरस्वती महासरस्वती देवी भक्तानुग्रहकारिणी ईशावास्या महामाया महादेवी महेश्वरी मातृका जीवरूपिणी नित्या सर्वगतानन्ता निरञ्जना नित्यप्रकाशिनी देवी स्वप्रकाशस्वरूपिणी त्रिपुरा भैरवि विद्याहंसा वागेश्वरी शिवा वाङ्मात्रा च कालरात्रि त्रिलोचना महाकाली कपाली सा महागौरी त्रिलोत्तमा काली करालि विक्रान्ता कामाक्षी शुभा चण्डिका चण्डरूपा च चा, चामुण्डा लिङ्गधारिणी त्रैलोक्य विजया देवी त्रैलोक्य विजयोत्तमा सिद्धलक्ष्मीर् उमा भगवती दुर्गा चण्डी दाक्षायणी परा प्रत्यङ्गिरा धरा वेला लोकमाता हरिप्रिया पार्वती च रमा देवी ब्रह्मविद्याप्रदायिनी अरूपा बहुरूपा चा विद्रुपानन्तरूपिणी पञ्चभूतात्मिका वाणी पञ्चैका पञ्चरूपिणी षष्टिदा पूजिका पडितरमुक्तिभुक्तिप्रलाम्बिका गायत्रिसाङ्ख्यसम्भूता सावित्री प्रणवामृता देवमाता सुरेशानी वेदगर्मात्मिका कृतिः सङ्ख्या व्यक्तिप्रकृतिर्मोहिनी यश विद्या महाविद्या गुह्यविद्या विभावरी ज्योतिष्मती महामाता सर्वमन्त्रफलप्रदा दारिद्र्यध्वंसिनी देवी हृदय ग्रन्थि भेदिनी सहस्रादित्यसङ्काशा चन्द्रिका चन्द्ररूपिणी आकारा दीक्षकारान्ता मातृकावरणरूपिणी समाशान्ता च सावित्री गायत्री प्रणवाक्षरा शाकम्बरी वैष्णवी च सर्वदेव नमस्कृता नवदुर्गा विशालाक्षी करवीरनिवासिनी अब्जिका कौलिका शास्त्री वीणा पुस्तकधारिणी सर्वशक्तिस्त्रिशक्तिश्च ब्रह्मविष्णुः शिवात्मिका इडा पिङ्गलमध्यस्था मृणालतनुरूपिणी यज्ञसेना ध्रुवा दीक्षा दशिणा सर्वमोहिनी अष्टाङ्गयोगिनी देवी निर्बीजा गोचरा सर्वतीर्थस्थिता सिद्धा भूपर्वतनिवासिनी वेदशास्त्र षडङ्गपदविक्रमा षडङ्ग पद विक्रमा शिवा धात्री शुभानन्दा व्रतिनी मौनिका देवी ब्रह्माणि ब्रह्मचारिणी एकाक्षरपरा तारा तारका भयभञ्जनी ऋतम्भरा निराधारा निराकाराधिकाक्षराकाकुरमा वस्या पौर्णमासी दिनिवाली विशालाक्षी रक्षोग्नि पुष्टिकारिणी दुष्टविद्राविणी देवी सर्वोपद्रवनाशिनी जया च विजया चैव जयन्ती च पराजिता युद्धावहामहादेवी सर्वभूतनिवासिनी अयुतायुद्धरूपा च सर्वरूपिणी समुद्रवसनीशानि ब्रह्माण्डश्रोणि मेखला पञ्चवक्त्रा दश भुजा शुद्ध शारदा शाङ्करी धारा सर्वशस्त्रास्त्रधारिणी गङ्गा सरस्वती वेणी यमुना नर्मदा तथा रक्ता पिता सिता शर्वा सर्ववर्णा निरेश्वरी गुर्वी कात्यायनी शुभ्रा समसारार्णवतारिणी कपिका कर्णिका शोणा मल्लिका नवमल्लिका कौशिकी चक्रिया देवी सबला चक्रिका स्थिता सर्वभक्त्यात्मिका तर्वी भक्तिर्विजयात्मिका दिग्वासा नववासा च कर्णिका कमलोद्भवा सुक्त लक्षणा, देवी दुर्गा सुप्त प्रबोधिनी श्रद्धा मेधा धृति प्रज्ञा धारणा शान्तिरेव चा वधिरेष्टा मनस्विनी विभक्ता वैष्णवी माया सर्वमाया प्रभञ्जनी महेन्द्री मानपुष्टाङ्गी महेन्द्रा तालरूपिणी अवस्थात्रय निर्मुक्ता सर्वरोग विवर्जिता येषणात्रय निर्मुक्ता गुणत्रय विवर्जिता योगज्ञानैकरं याच योगज्ञानपरायणा त्रयी विश्वा विशोकाख्या वेदान्तज्ञानरूपिणी भारती कमला भाषा पद्मा पद्मावती प्रिया गौतमी गोमती गौरी नरहंसप्रवाहिनी नारायणी प्रमाधारा जाह्नवी शङ्करात्मिका व्याघ्रचर्म परिधाना नागयज्ञोपवीतिनी निर्मासा भस्म दिग्धाङ्गी ब्रह्मकालस्वरूपिणी विषयणा च विशालाक्षि छाया देवी सुरेश्वरी चित्रघण्टा सुनन्दाश्रीर्मालिनी मनुसम्भवा स्तम्भना स्तम्भिनी वीणा भ्रामिणी कृति मोहिनी द्वेषिणी रुद्र पुण्या कल्याणी लाभकारिणी देवदूती महादूती स्वप्नदुर्गाष्टभैरवी सूर्यचन्द्रार्धमात्राया ग्रहनक्षत्ररूपिणी बिन्दुनादकलातीता बिन्दुनादकलात्मिका दुर्जना दुर्जया कारा कला षोडशसंयुता काशपी कमला देवी नाभिचक्रन्निवासिनी षडाधारस्थिता गुह्या देविका चक्ररूपिणी आदित्या शर्वरी शुभ्रा शुम्भसुरनिवर्हणी त्रिशिङ्खा विशिखा शुभ्रा कर्मनिर्मूलकारिणी आदिलक्ष्मीर्गुणाधारा शुद्ध ब्रह्मात्मिका बला कृतब्रह्मा सुखाधारा सर्वचित्रस्वरूपिणी मृतसञ्जीविनी देवी कामिनी कामवर्जिता निर्वाणभाग्यदा देवी हौसिका कौशिकी क्षमा अविद्यागुणिनी वेदा निर्गुणा खंडिता सदा सौमिनी वेदवी जाख्रा शबला चक्रधारिणी दंडिनी मुंडिनी व्याघ्री शङ्किनी सोमसम्मता सौत्रामिणि सदानन्दा पञ्चबाणप्रभञ्जनी बाणशोणसहस्राक्षि सहस्त्र पादुका सन्ध्यावली त्रिसन्ध्याख्या धारिणी राजिकारत्नमाला च कामधेनुर्गुरुक्रमा चिन्तामणि रोषा देवी कर्णिका स्वर्णभूषणा अश्वस्था वारुणी सेना काशिकामप्रभञ्जनी पञ्चप्रणवरूपाध्या कान्ता काम्यक्तरानना मन्त्रब्राह्मणविद्या च अथर्वणा श्रुतिशून्या कल्पनावर्जिता सती सत्यज्ञात्री प्रभा सत्यज्ञात्रिप्रभामैत्री प्रकृतिपार्वणा सती अवर्णा पञ्चवर्णा च सुवर्णा भुवनेश्वरी त्रैलोक्यमोहिनी विद्या सर्वधाराक्षरेश्वरी हिरण्यवर्णा हद्मी सर्वोपद्रवनाशिनी कैवल्यपदवी लेखा सूर्यमण्डलसंस्थिता सोममण्डलमध्यस्था मध्यस्था नक्षत्रं मण्डले स्थिता वायुमण्डल मध्यस्था सर्वसिद्धान्तमार्गस्था वर्णावर्ण शतरुद्रा संहरन्ती सर्वसंहारकारिणी चक्रिका चक्रमार्गस्था चक्रमार्ग प्रवर्तिनी कौलिकी च यक्षिणी षडि पावनी सुलभा पौरुषि पुष्पि प्रवर्तिका अर्धनारेश्वरी देवी सर्वविद्या प्रदायिनी पार्वती पौरुषि विद्या सर्वोपनिषदा स्थिता त्रिकालज्ञानता नन्दिनी कमलासना रक्षा शान्ति प्रधा देवी गन्धर्वी गन्धवाहिनी अचिन्त्य लक्षणा गोत्रा नाम सप्तमात्रा परिच्छिन्ना कैवल्यज्ञानदीपिका व्योमकेशखिलाधारा पञ्चकोश विलक्षणा पञ्चकोशात्मिका देवी परब्रह्मात्मिका भुषम् जराजया जयन्ती लोकमाता प्रसूतिका वाग्देवी भरणा कान्ता सर्वसामान्यसंस्थिता उष्टाङ्गा च चतुष्षष्ठी गणिका विद्यया चिन्ता कालिन्दी कर्षिणी श्यामा यक्षिणी किन्नरेश्वरी केतकी मल्लिका शोणा वाराही च घराघरा नारसिन्ही महोग्रास्या भक्ताना मृत्युनाशिनी अन्तर्बहिस्थिता लक्ष्मीर्जरामरणनाशिनी त्र्यम्बका च महामारी सोमसूर्याधिलोचना अदितिर्देव माता च सुमित्रा च सुयोलिका अष्ट प्रकृतिरिष्टा विभ्रष्टा विकृति कृती दुर्भिक्ष ध्वंसिनी सीता सत्यस्वरूपिणी ख्यातिश्च भार्गवी देवी देवयाना तपस्विनी शाकम्भरी महाघोरा गरुडोपरि संस्थिता मन्त्र व्याकरणाकारा ज्योतिश्शास्त्रस्वरूपिणि सुषुमना नाडिभेदिनी कालचक्रप्रयुक्ता सा कालचक्र प्रवर्तिनी शारदी मतिर्ज्येष्ठा श्रेष्ठा वै सर्वदीपिका वैनाशकी वरा रोहा श्रेणी मौली च बरबरा जृम्बिणी जृम्बिणी जृम्बा गणिका मणिका परा शरभा चन्द्रिका नन्दा सर्वव्याधि प्रभेशजा देवकी देवशङ्काशा बारदी करुणाकरा शाम्भवी सर्वसम्पन्ना सर्व प्रभञ्जनी एकमात्रा द्विमात्रा च त्रिमात्रा च तथा परा अर्धमात्रा तथा सूक्ष्मा स्वगम्या च तथा परा एकवीरा विशेषाख्या षड्वर्गाथ मनस्विनी निष्कर्मा निष्कला लोका ध्याना कर्मात्मिका गुणा सुसान्द्रानन्द सन्दोहा व्योम केशा निरूपिणी गद्यपद्यात्मिका वाणी सर्वलङ्कार सामवेद पदन्यासा सत्कृता सत्कृता बला षडर्क कर्कशाकारा सर्वतर्क विवर्जिता आदिवर्णा सुवर्णाभा तपः सत्पररूपिणी ब्रह्मण्या ब्रह्म सन्ताना वासभक्त्या जनेश्वरी पुराण न्यायमीमांसा धर्मशास्त्राङ्गमिश्रिता वेदा वेदवती सर्वा हंस विश्वेश्वरी जगद्धात्री जगन्निर्माणकारिणी नारायणी महादेवी सर्वसत्त्वप्रवर्तिनी हिरण्याबाहुरूपासा हिरण्यपदसम्भवा कैवल्यपदविपुण्य विपुण्य कैवल्यपद कै गोचरा हिरण्यपदसम्भवा भरणावरणाधारा सर्वलोकप्रवर्तिका एकाक्षरपरायुक्ता सर्वदोषप्रभञ्जनी पाशाङ्ग कुशधरा देवी वेणी वादाक्षसूत्रिका कपालिनी महादंश्रा भ्रुकुटी कुटिलानना एकमूर्तिस्त्रयी धारा मधुकैटभञ्जनी सर्वा वासा सुवस्त्रा चा बृहती जगती समा छन्दस्त्रिष्टु प्रतिष्ठा च कल्याणी रक्षणात्मिका चक्षुष्मती महाघोरा खड्गचर्मधरासिनी छन्दस्त्रिष्टु प्रतिष्ठाङ्का कलमाशि करुणात्मिका शिल्पविद्याश्रया देवी सर्वतो भद्रकारिणी अचिन्त्य सिद्धा सुस्त्र भाषनि तम्बिनी सर्वविद्यार्थ सर्व मातृका क्रिया स्वाहा स्वधा स्वरूपा च त्रयी विद्या सदानन्दा त्रयिविद्या सदा शिवा सर्वज्ञा सर्वसाक्षी च प्रसन्ना च चराचर अणिमादि गुणोपेता पराकाष्ठा परा गतिम् हंसयुक्त विमानस्था हंसारूढा शशिप्रभा भावना वासना वेत्तिप्रकृतिकमलामला तन्त्री तन्त्री विचित्राङ्गी व्योम गङ्गा बलिप्रिया वारुणी वरुणा वेषारुग्रजुग् महानन्द नदी पुण्य गङ्गा पुण्याङ्गनाश्रया समाधिर्वारणाध्येया श्रोतव्या श्रोत्रियाघृणीः रामप्रिया महादेवी सुपसद्रा भृजारुणा निपातारुन्धती जङ्घ्या सर्वमाता विशेषणी आसीना च शयाना च तिष्ठन्ती धावतीति च लक्ष्मीर्लक्ष्मीरूपा च स्वरूपा गणिकाकृतिः एकरूपा तपोरूपा स्वरूपा च तथा कृतिः स्वराकारा निराकारा श्रीयुक्ता च विशेषतः गम्भीरा गहना गृह्या शेषवासुकि विश्रान्ता ब्रह्माण्ड फल करुणारुण कीलका मन्त्र कीलका शक्ति बीजात्मिका शर्वा मन्त्रा मन्त्र फलात्मिका आज्ञेयी पार्थिवी वावी वारुणी व्योम सत्यज्ञानात्मिकानन्ता ब्राह्मी देवी सनातनी अविद्यावासिनी माया प्रकृतिर्मोहिनीति च शक्तिराधार शक्तिश्च वक्रा रौद्री महामारी मारी जमानरूपिणी विरा विराजमानस्था सर्वमार्ग प्रदायिनी त्रिकाल जाढापहा मृढानि च भवानी भवभञ्जनी भञ्जनी धात्री देवी त्रिलोचना परचित्तविधानज्ञा विशेषगुणसंशया हिरण्यकेशिनी देवी ब्रह्मसूत्रविचक्षणा एकादयुत पर्यन्ता वर्णमात्रात्मिका परा मधुयज्ञा मधुमती मधुना सा मधुप्रिया माध्वी महाभागा स्निग्धाङ्गी च तरस्विनी विष्णु शिव ध्येया व्याच विशेषतः नाभौ वक्नि शिखाकारा ललाटी चन्द्र भ्रूमध्ये भास्कराकारा कृत्तिका द्यूढ संस्थाना काशिकामात्मिकात्मिका विद्या विद्यात्मिका देवी पञ्चभूतात्मिकाक्षया सर्वमन्त्राक्षरा बीजा सर्वकामप्रदायिनी कामप्रदायिनी देवी सप्तावर्णमातृका वराजपुरुषा भद्रा कुमारी कुशलात्मिका अचला विचला देवी शिव शिवात्मिका हिमविन्ध्या कावेरी रश्मिसम्मितः योगनिद्रा महानिद्रा वनिता राधिता श्रिया दासूर्पणाभिदारम्भा सर्वकामार्थदायिनी अजपाना मया विद्या महालक्ष्मी सरस्वती कसादैकाक्षरा देवी जीवन्ती जीवमातृका आसुरी राक्षसी देवी कल्याणी कल्पना पञ्चसामात्मिका देवी सप्त तथा उद्गिथोपासना रूपा पञ्चाग्नि विधसा कृतिः प्रेकाग्निचिद्धना चापि सर्वविज्ञेश्वरी तथा भक्तिलभ्या महादेवी ज्ञानेनापि विशेषतः सर्वरक्षा महामाया ऋषिदेव नमस्कृता अष्टाष्टक महारूपा प्रत्यक्षाति प्रमातृका वेदशास्त्रप्रभातीता प्रभातीता मिथ्या प्रपञ्चवादिनी सत्यप्रपञ्चवादाख्या विशोकाशोक नाशिनी भौतिका भूत सूक्ष्माध्यायादिभूतादिदेवता अधिलोकादि पञ्चाख्या पञ्चाख्या उद्ग्राहिनी कला वेद्या चेतना चित्तरञ्जनी एकसङ्ख्या परार्धान्ता संख्या सङ्ख्येयरूपिणी समुद्रव्यो मध्यस्था व्योम बुद्धिः समाश्रिता वीणा सरस्वती देवी वैष्णवी विष्णुसम्भवा वलितय समायुक्ता भारती भरताश्रया शद्ब्रह्मात्मिका देवी ज्ञान ब्रह्म परात्मिका कालिकेयी महारावा महोदधिजलाश्रया वडवाग्नि मुखा देवी योगिनी योगदायिनी महाभूता महामाया महाविद्याप्रदायिनी पञ्चभूत महाग्रासा पञ्चभूताधिदेवता सर्वप्रमाणसम्पत्ति सर्वापदनिवारिणी ब्रह्माण्ड बहिरन्तस्था वर्णमात्राधिदेवता महामाता महाभोक्त्रि मङ्गलाच्य समाश्रया आर्या शिवकरा देवी प्रवरा परहेतुकी हेतुकी हेतुमालाचा त्रिशिखा पञ्चलोचना सर्वाङ्गसमदाचारा मन्युहास्य परम्परा गीता गाथात चन्द्राभा सर्वातर्ज्योतिरूपिणी